सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। किञ्चन गुरुकुलं तत्र प्रवेशः न सुकरः। गुरुः शिष्यान् बहुधा परीक्ष्य योग्यान् एव शिष्यत्वेन स्वीकरोति स्म। श्रावणपूर्णिमादिने एव तत्र प्रवेशावसरः। अतः तस्मिन् दिने प्रवेशं प्राप्तुं बहवः तरुणाः उपस्थिताः आसन्। गुरुः सर्वान् उपवेश्य अपृच्छत्, भवद्भिः गुरुकुलाय दातुं किं किम् आनीतम्? सर्वे स्वस्य स्वस्य गृहकुलादिविषये वदन्तु इति। कश्चन तरुणः धान्यगोणीम्, अपरः धनम्, अन्यः सुवर्णम्, इतरः धान्यधनाद्युभयं च आनीतवान् आसीत्। सर्वे आत्मना आनीतस्य विवरणं श्रावितवन्तः। स्वस्य पितृपितामहादयः कीदृशाः इत्यादिकमपि श्रावितवन्तः ते। आचार्यः सर्वेषां कथनं समन्दहासम् अशृणोत्। कश्चन तरुणः किमपि न आनीतवान् आसीत्। स्वस्य पित्रादीनां विषये किमपि न अवददपि। तद् लक्षितवान् आचार्यः तम् अवदत्, भोः, त्वया स्वकुलविषये, पित्रादीनां वृत्त्यादिविषये, धनाद्यानुकूल्यविषये च किमपि न उक्तमेव ननु? सर्वं विस्तरेण श्रावय। तदा सः तरुणः अवदत्, श्रीमन्, मम कुलविषये, पितृपितामहादिविषये च कथनेन किं? तत्र सर्वथा अनास्था मम। अहं तु अत्र स्थित्वा ज्ञानं विस्तार्य भगवत्साक्षात्कारं प्राप्तुम् इच्छामि। तदृते अन्यत्र क्वापि मम मतिः न प्रवर्तते। अन्यैः इव त्वया अपि किमपि आनेयं ननु? किमर्थं रिक्तहस्ततया आगतं? यद् आनीयते ततः तव निमित्तम् एव व्यवस्था परिकल्पयिष्यते अत्र, गुरुणा उक्तम्। तदा सः तरुणः अवदत्, श्रीमन्, मम निमित्तं केनापि कापि व्यवस्था परिकल्पनीया नास्ति। तद्विषये मम आस्था अपि नास्ति। ज्ञानप्राप्तिः, साधनामार्गे अग्रे गमनं च मम लक्ष्यम्। अन्यत् किमपि न चिन्तयामि अहम्। भाविनि काले कदाचित् भोजनमेव न प्राप्येत चेत् त्वं किं कुर्याः? प्राप्त्यप्राप्तिविषये मया कापि चिन्ता न क्रियते। ज्ञानसाधनयोः विषये एव मम आस्था। साधुवत्स, भूतभविष्यतोः विषये कामपि चिन्ताम् अकृत्वा यः लक्ष्यैकनिष्ठः स्यात् सः एव साधनामार्गे अग्रे गच्छेत्। समुचिता दृष्टिः तव इति सहर्षम् अवदत् आचार्यः।